श्रीमहागणाधिपतये नमः मम वक्त्रे सरस्वती तिष्ठतु श्रीकामाक्षी मनोभ्रमं दहसित ज्योतिष्प्ररोहे तवाीतस्वेतिम सार्वभौमसरणि प्रागल्भ्यमभ्येयुषी चन्द्रोऽयं युवराजतां कलयते चेटीधुरं चन्द्रिका शुद्धा सा च सहचरी साधर्म्यमालं भते ज्योस्सा किं तनुते परं तनुमता मोष्यप्रशान्तिम् न्दस्मितरोचिषा तनुमतां, कामाचिरोचिष्णुना सन्तापो विनिवार्यते न भव यत्प्राचुर्यमङ्कूर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते वैमल्यं कुमुदश्रिया हिमरुचिकात्यैव वत्सं भुक्षते ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्त्यैव सम्पद्यते स्वच्छत्वं नवमौक्तिकस्य परमम् संस्कार ते दृश्य ते काम स्मितधिधिर्विशमा नैसर्गिको भासते प्राकाश्यं परमेश्वर प्रणयिनी त्वन्मंदहास स्त्रियः श्री कामाक्षी श्रीकामाक्षी मम क्षिणोतु ममता वै च यद्भीत्येव विनीर्यते हिमकरो यद्भीत्येव निलियते हिमकरो मकरो ण्डली च चा सरसि मध्ये मृणाली च सा हेरम्बे च गुहे च हर्षभरितम् वात्सल्यमं कूरयत् आरद्रोहि पूरषे सह भुवन् प्रेमाकुरं व्यञ्जयत् आनम्रेषु जनेषु पूर्णकरुणा वैध्यमुत्तालयत् कामाक्षि स्मितमञ्जसा तव कथम् आकारं मया कथ्यते ज संगमं वाणी प्धति दूरभोपि सतत वहन आशात पशु दुर्लभि कलय पत्यो पशूनातीक्ष वस्मतामृतरस्यम दो यि स्पन्धता श्रीकामाक्षी महेश्वरी श्रीकामाक्षी महेश्वरी निरुपमप्रेमा प्रक्रमम् नित्यं य प्रकटीकरोति सहजामुन्निद्रयन् माधुरि

फनडम्भरे च हृदये कीर्तिप्ररोहे च मे कामाक्ष्या मृदुलस्मितां सुनिरकरा दंक्षां ते वीक्षणे मन्दाक्ष मं दाक्षग्रहिरा हिमद्युतिमयूका क्षेपदीक्षा कुरा दाक्ष्यं पक्ष्मलयन्तु सूक्ष्मं मोक्षपदं निरीक्षितुमपि प्रक्षालयेयुर्मनः जात्यासीतलसीतलानि मधुरा एतानि पूतानी ते गङ्गानीव पयां शि देवि पटला ज्ञल्पस्मितज्योतिषां येन पङ्करपरम्परा मरिणता ज्ञानात् उतरामधिय दिशणां प्रक्षालयन्तु क्षणात